अस्तु करचरणं कुर्मः अन्यः। ओ श्वानि देव सवितुर्तुरितानि परासु वा यद्भद्रं तन्न आसु वा वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् श्रौत्रार्हन्ति च नैर्पुण्यैर्महर्षिभिर्हर्दिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरान् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायो चराः। नमः पाणिनिकात्यायन पतञ्जलिभ्यश्च विद्यासम्प्रदायकर्तृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 37 पाठः गतपाठः प्रवृत्तः अभूत्। नैव 37 पाठः गतपाठः प्रवृत्तः अभूत्। अस्मिन् 37 पाठे आम्, खित्तिनव्ययस्य इति सूत्रस्य तत्र शुनिन्धयः खित्यनव्ययस्य इति सूत्रस्य किञ्च वातशुनि तिलशर् तिलशर्धे श्वजधे तुदजहातिभ्यः खशोपसङ्ख्यानमिति वार्तिकस्य च उदाहरणानि दृष्टानि। शुनिन्धयः तिलन्तुदः शर्धञ्जहाः माशाः शर्धः अपानशब्दः तञ्जहति इति विग्रहः जहातिः अन्तर्भावितरण्यर्थः इति। हा धातोः यद्यपि अत्र णिच् प्रत्ययः न विहितः तथापि णिजर्थः तत्र अन्तर्भूतः भवति। तत्र प्रयोगसामर्थ्यात् शब्दशक्तिस्वाभाव्यात् इति सविस्तरं काचित् चर्चा गते पाठे अस्माभिः कृता। एषः 37 पाठः प्रवृत्तः। अधुना तावत् अस्माकं क्रमे 38 पाठः पूर्वकृदन्तप्रकरणस्य अस्य वैयाकरणसिद्धान्तकौमुदीग्रन्थस्य आरब्धः भवति मान्यः। हा, इदानीं प्रश्नः आसीत्। कस्य प्रश्नः? सुधा महोदयायाः प्रश्नः आसीत् वा? सुधा रामानुजन् महोदय। आं महोदय, आं महोदय। भवती धन्यवादः। पृष्टवती यत् नमस्कारः सर्वेभ्यः इति वा नमः सर्वेभ्यः इति वा? अस्तु तर्हि आमाम्। हा, सर्वेभ्यः नमस्कारः इत्यपि साधु, ओके। नमः सर्वेभ्यः इत्यपि साधु, उभयतः अपि भवितुमर्हति। नमः इत्यस्य योगे तु चतुर्थी भवत्येव। नमः स्वस्ति स्वाहा हा स्वधा लम्ब षड्योगाच्च इत्यनेन सूत्रेण। सर्वेभ्यः हा नमस्कारः इत्यत्र तादर्थ्ये चतुर्थी वक्तुं शक्यते। तादर्थ्ये चतुर्थी वाच्या इति वार्तिकम् अस्ति। नाम हा सर्वेषां कृते अयं नमस्कारः वर्तते इति अर्थे। हा सम्यक्? धन्यवादः। अस्तु, सम्यक्। प्रकृतम् अनुसरामः। तत्र इदानीम् अग्रिमं सूत्रम् अस्माभिः पठनीयं वर्तते। वयं खश् प्रत्ययस्य प्रसङ्गे स्मः। एजेः खश् इत्यतः आरभ्य जनमेजयः तत्र उदाहरणं साधितमासीत्। पुनश्च खशन्निमित्तीकृत्य अरुर्षदजन्तस्य मुम् इति व्यवस्था दृष्टा। किञ्च खशं खितम् एव च निमित्तीकृत्य खित्यनव्ययस्य इत्यनेन पूर्वपदस्य ह्रस्वस्य व्यवस्था दृष्टा। इदानीं खश् प्रत्यय विधायकं सूत्रान्तरम् अस्माभिः पठ्यते।
नासिकास्तनयोर्ध्माधेटोः इत्यस्ति सूत्रम्। अस्य सूत्रस्य पदच्छेदम् आदौ विचारयेम। नासिका च स्तनश्च, नासिका स्तनौ तयोः, नासिकास्तनयोः इतरेतरयोगद्वन्द्वः भवति। आम्, अत्र एषा सप्तमी विभक्तिः भवति। सप्तमी विभक्तेः द्विवचनान्तम् इदं रूपं भवति। नाम सप्तमी विभक्तिः अस्ति चेदपि परन्तु एषा परनिमित्तसप्तमी नास्ति। न उपपदव्यवस्था। श्रूयते महोदय। हरि ओम्। अन्यैः कैः अपि न श्रूयते वा? वंशीजी। श्रूयते हा, श्रूयते महोदय, सम्यक् श्रूयते। हा, तर्हि महोदय। सम्यक् श्रूयते आचार्य। हा, महोदय, भवत्याः नेट्वर्क् समस्या स्यात्, कृपया परिशीलयतु। अस्तु। आम्, तर्हि नासिका स्तनयोः इति सप्तमी विभक्तेः द्विवचनान्तम् अस्ति। अ, यथा मया उक्तमेव, एषा सप्तमी परनिमित्तसप्तमी नास्ति। नाम तस्मिन् इति निर्दिष्टे पूर्वस्य इत्यनया परिभाषया एषा अत्र व्यवस्था न क्रियते, अपि तु एषा उपपदव्यवस्थापिका सप्तमी अस्ति। तत् प्रकरणारम्भे अस्माभिः पठितमेव, तत्रोपपदं सप्तमीस्थम् इति। तत् कृत्यप्रकरणस्यापि आरम्भे पठितमासीत्, भवन्तः स्मरेयुः। कृत्यप्रकरणस्य वा पूर्वकृदन्तप्रकरणस्य एव आरम्भे। आम्, नाम नासिका इति उपपदम् अत्र अपेक्षितम्। उपपदं किमिति पूर्वं विस्तरेण चर्चितमस्ति। स्तनः इति च उपपदम् अपेक्षितम्। ततः अत्र द्वितीयं पदं भवति ध्माधेटोः इति। ध्मा, ध्माश्च धेट् च, ध्माधेटौ इतरेतरयोगद्वन्द्वः भवति। तयोः, ध्माधेटोः इति। एषा षष्ठी विभक्तिः भवति मान्यः। ध्माधेटोः षष्ठी विभक्तेः द्विवचनान्तम् इदं भवति। परन्तु विशेषः एषः वर्तते यत् ध्माधेटोः इति षष्ठी व्यत्ययेन पञ्चम्यर्थे वर्तते। नाम अस्याः षष्ठ्याः अर्थः पञ्चमी अस्ति। एतादृशाः विचाराः पूर्वमपि आगताः आसन्। नाम यथा वेदे विभक्तिः काचित् अन्या भवति, परन्तु तस्याः विभक्तेः अर्थः कश्चन अन्यः भवति। यथा अत्र विभक्तिः अस्ति षष्ठी, परन्तु षष्ठ्यर्थः अत्र न भवति। अत्र तु पञ्चम्यर्थः स्वीक्रियते। व्यत्ययो बहुलम् इत्यत्र व्यत्ययग्रहणसामर्थ्यात् इति। समीचीनं। तर्हि षष्ठी अस्ति परन्तु अर्थः पञ्चम्याः वर्तते इति कृत्वा तस्मादित्युत्तरस्य इति पञ्चमी, पञ्चम्यर्थस्य अथवा पञ्चमी विभक्तेः अर्थस्य नियामिका अस्ति या परिभाषा, सा परिभाषा अत्र उपस्थिता भवति। तया परिभाषया अत्र नियमः क्रियते यत् ध्मा इति धातोः, धेट् इति धातोः च, अपि च उपपदद्वयम् अस्ति अत्र। नाम द्वे उपपदे नासिका इति एकम् उपपदम्, स्तनः इति अपरम् उपपदम्। तर्हि न अत्र यथासङ्ख्यमनुदेशः समानाम् इत्यनया परिभाषया प्रथमायाः नासिकायाः सम्बन्धः तत्र ध्मा इति धातुना सह भवति। द्वितीयस्य स्तनस्य उपपदभूतस्य सम्बन्धः धेट् इत्यनेन सह भवति। समीचीनम्। एवं यथासङ्ख्यनियमः अपि अत्र अवगन्तव्यः।
इदानीं किं किम् एतत् सूत्रं प्रति अनुवर्तते तत् चिन्तनीयम्। मन्यः धातोः प्रत्ययः परश्च एते अधिकाराः तु अत्र सर्वत्र सम्बध्यन्ते एव। एजेः खश् इति सूत्रात् खश् इति अनुवर्तते। सुपिस्थः इत्यतः सुपि इति अनुवर्तते। कर्मण्यण् इत्यतः कर्मणि इति च अनुवर्तते। अतः तत्र सूत्रस्य अर्थः अस्माभिः द्रष्टव्यः वर्तते। एकक्षणम्। हाँ। तर्हि सूत्रस्य कः अर्थः लब्धः? सूत्रस्य अर्थः लब्धः, नासिका इति उपपदं यदा भवति द्वितीयान्तं कर्मभूतं नासिकाम् इति रूपेण, स्तनः इति च उपपदं यदा भवति कर्मरूपं स्तनम् इति द्वितीयान्तरूपेण, तदा धमाधातोः धेट धातोः च खश प्रत्ययः भवति इति सूत्रस्य अर्थः भवति। समीचीनम्। हाँ, अत्र वार्तिकं किञ्चन वर्तते। क्षणमेकं, किं वक्तुमिच्छति वार्तिककारः? अस्तु अस्तु। अत्र वार्तिकं सूत्रस्य अर्थः अवगतः स्यात् इति चिन्तयामि। सन्देहः यदि स्यात् प्रष्टुमर्हन्ति। ग्रन्थकारः कथयति यत् प्रकृते किञ्चन वार्तिकम् अस्ति इति। एकक्षणम्। मन्यः अत्र यथासङ्ख्यनियमः नापेक्षितः। पूर्वं मया सामान्यतया उक्तं, नाम उपपदे अपि द्वे स्तः, धातु अपि द्वौ स्तः। तथापि अत्र यथासङ्ख्यनियमस्य प्रवृत्तिः न भवति। यथासङ्ख्यनियमस्य प्रवृत्तिः न भवतु तदर्थमेव अत्र वार्तिकं पठ्यमानम् अस्ति। किम् उच्यते? आ, स्तने धेटः, अत्र वस्तुतः पाठभेदः अस्ति मन्यः। स्तनधेटः इति नास्ति, स्तने धेटः। अहं किञ्चन अत्र पाठभेदं द्रष्टुमिच्छामि। एकक्षणम्। नासिकास्तनयोर्ध्माधेटोः, अत्र पश्यामः। नासिकास्तनयोर् अत्र पश्यन्तु, कौमुदी अस्ति खलु? अत्र पश्यन्ति खलु? स्तने धेटः नासिकायां ध्मश्च इति वाच्यम्। सम्यक्। काशिकायामपि एतानि वार्तिकानि सन्ति। स्तने धेटः, नासिकायां तु ध्मश्च धेटश्च इति। हम्म। आगच्छन्तु पुनः कौमुदीग्रन्थं प्रति। किं कथयति? अत्र एकारं स्थापयन्तु। स्तने मध्ये स्पेस् भविष्यति। स्तने धेटः नासिकायां ध्मश्च इति वाच्यम्। नाम स्तने उपपदे सति धेट धातोः खश् प्रत्ययः भवति। समीचीनम्। एतत् वस्तुतः यथासङ्ख्यनियमेनापि लभ्यते। यतः द्वितीयम् उपपदं किमस्ति? स्तनः। द्वितीयः धातुः कः अस्ति? धेटः। अत्र तु भवतु, परन्तु नासिकायां धमश्च इति वाच्यम्। नासिका इति उपपदे सति तु धेट धातोः अपि च धमा धातोः अपि
खश अपेक्षितः एतदर्थं वार्तिकम् अस्ति। पुनः वदामि, अवधानेन शृण्वन्तु। यथा अधुनैव अहं प्रक्ष्यामि तदा भवद्भिः वक्तव्यम्। सूत्रं दृष्ट्वा ज्ञायते यत् द्वे उपपदे स्तः नासिकास्तनौ द्वौ एव धातु स्तः ध्माधेटौ। अतः यथासङ्ख्यमनुदेशसमानम् इत्यनेन यथासङ्ख्यनियमस्य प्रवृत्तिः स्यात् खलु। परन्तु यथासङ्ख्य प्रवृत्तिः यदि अत्र स्यात् तर्हि इष्टानि रूपाणि न लभ्येरन्। यतोहि स्तने उपपदे धेट् धातोः तु खष् प्रत्ययः अपेक्षितः, परन्तु नासिका इति उपपदे सति ध्मा धातोः अपि खष् अपेक्षितः, धेट् धातोः अपि खष् अपेक्षितः। येन नासिकान् धमः इति रूपमपि स्यात्। यद् अचिरेण साधयिष्यते नासिकन्धमः इति रूपमपि स्यात्, नासिकन्धयः इति रूपम् अपि स्यात्। समीचीनम्। अतः अत्र यथासङ्ख्य नाम लक्ष्यं पुरस्कृत्य नियमप्रवृत्तेः बाधनाय वार्तिककारेण वार्तिकवचनं कर्तुम् आपतितम् इति एतस्य वार्तिकस्य अत्र प्रयोजनं भवति। वदन्तु, एतावान् विचारः अवगतो वा? महोदय हम्म, नमस्कारः महोदय। आम्, इत्युक्ते तत्र आम्, द्वयोः धातोः नासिका उपपदं भवति इति एव अवगमनं भवति किल। आम्, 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 यथासङ्ख्यम् इत्यनेन एकस्य पदस्य एकेन सह तत्र अन्वयः भवति, परन्तु अस्मिन् तु द्वयोः धातोः अन्वयः भवेत् इति कारणात् तत्र यथासङ्ख्यस्य उपयोगः नास्ति, परन्तु वार्तिकस्य उपयोगेन तत्र द्वयोः धातोः अन्वयः भवति इति उक्तं वा? आम्, यथासङ्ख्यनियमबाधनाय वार्तिकम्। अपि च नासिका इति उपपदे सति ध्मा धातुः अपि खष् भवेत्, धेट् अवगत धातुः अपि अवगत खष् भवेत्। एतत् हा हा सत्यं। यदि यथासङ्ख्यम् उपयोगं कुर्मः तर्हि तत्र तु न भवति। अस्तु, सत्यं, समीचीनम्। सत्यम्। एवं सवार्तिकः नाम वार्तिकसहितः सूत्रार्थः भवद्भिः ज्ञातः चेत् तर्हि उदाहरणानां साधनाय अधुना क्लेशो नैव भविष्यति। पश्यन्तु इदानीम्। आदौ स्तने उपपदे खशः उदाहरणं पश्यामः। तथा हि स्तनं धयति इति स्तनन्धयः। धेट् धातुः पानार्थे भवति मान्यः। यथा पा धातुः पानार्थकः भवति, पिबति पिबतः पिबन्ति, तद्वत् धयति धयतः धयन्ति इत्यादीनि रूपाणि भवन्ति। एषः धातुः टित् भवति, टकारस्य इत् संज्ञा भवति, थे इति अवशिष्यते। तर्हि स्तनं धयति इति लौकिकविग्रहः भवति, स्तन अं धे इति अलौकिकविग्रहः भवति। नासिका स्तनयोर्ध्माधेटोः इत्यनेन सूत्रेण तत्र खष् प्रत्ययः भवति, तस्य अ अवशिष्यते। स्तन आ। एषः धातुः भुवादिगणीयः एव, अतः खशः शित्वं पुरस्कृत्य शप् अपि भवति। न वा? स्तन धे अ पररूपम्, स्तन धे अ अपि च अम् इति सुबोधातुपरादितेन सुबुलुक् अपि कुर्वन्तु। उपपदमध्ये इत्यनेन उपपदसमासः अपि भवति, तत्सर्वं भवन्तः
पुनः पुनः नाम अत्र इमानि उदाहरणानि बहूनि पठित्वा सः विषयः भवतां कृते सामान्यः एव स्यात्। अतः मुख्यं कार्यमेव वदन्नस्मि। हा, ततः स्तन धे अ एचो यवायावः इत्यनेन धे एतस्य एकारस्य अय इति आदेशं कुर्वन्तु। स्तन धय ततः धय इति खिदन्तम् अस्ति इति कारणतः तत्र अरुर्द्विषदजन्तस्य मुम् इत्यनेन सूत्रेण मुमागमः भवति। स्तन मु धय मकारस्य अनुस्वारः मौनस्वारः इत्यनेन स्तनन् धय अनुस्वारस्य ये परसवर्णः इत्यनेन तस्य अनुस्वारस्य एषः नकारः एव भवति। स्तनन्धयः नाम यः स्तनस्य पानं करोति तादृशः शिशुः स्तनन्धयः इति उच्यते। अथवा कश्चन गोशावकः अपि स्तनन्धयः भवितुमर्हति यः कोऽपि स्तनस्य पानं करोति प्राणिविशेषाणाम् अपत्यानि वा मनुष्याणाम्। स्त्रीलिङ्गे विशेषं कथयति। इदानीम् अत्र एतद् रूपं यदि अवगतं तर्हि अग्रिमः विचारः अपि स्पष्टः भविष्यति। मन्ये अवगतं स्यात्, नावगतं तर्हि प्रश्नः भवितुमर्हति। ननु अत्र विचार्यते यत् स्तनं स्त्रीलिङ्गे स्तनन्धया इति रूपं भवेत् अथवा स्तनन्धयी इति रूपं भवेत्। तर्हि दीक्षितः अत्र किं कथयति? धेटष्टित्वात् नाम धेट धातुः यः वर्तते सः टित् अस्ति। सम्यक्। धेटष्टित्वात् स्तनन्धयी इति रूपं भवति। नाम स्तनन्धय इति शब्दात् टिड्ढाणयद्वये सजदग्नये मात्र च तय ठक्टङ्गं कोरपः इत्यनेन सूत्रेण नी प्रत्ययः भवति। अतः स्तनन्धय ई यकारोत्तरवर्तिनः अकारस्य लोपः भवति। स्तनन्धयी इति स्त्रीलिङ्गे रूपं भवति। नाम काचित् स्तनस्य पानं करोति या सा शिशुः स्त्रीलिङ्गे अस्ति चेत् तर्हि स्तनन्धयी इति तत्र उच्यते। पुमान् अस्ति चेत् स्तनन्धयः इति उच्यते इति दीक्षितस्य मतम्। अपरे तु अत्र दीक्षितमतं खण्डयन्ति। यद्यपि अत्र नास्ति परन्तु व्याख्यां भवन्तः पश्यन्ति यदि तत्र रोचकः विचारः कश्चन अस्ति। अत्र पश्यन्तु धेटष्टित्वादिति पश्यन्तु। यद्यपि टिड्ढाणय इत्यत्र टिदाद्यन्तं यददन्तं प्रातिपदिकमिति व्याख्यातम् तथापि टित्वस्यावयवे अचरितार्थत्वात् नीबिति हरदत्तः इति। नाम प्रकृते टिदन्तं यद्वर्तते सः तु टिदन्तता तु धातोः वर्तते न वा? खष् यः विहितः सः टित् नास्ति खलु। टिड्ढाणयद्वयसजित्यनेन यदि नीपा भाव्यं तर्हि स्तनन्धय इत्यत्र अन्ते यः प्रत्ययः विहितः सः टित् स्यात्। अतः प्रकृते टित् यः अस्ति सः तु धातुः अस्ति, प्रत्ययः नास्ति। अन्ते च यः अकारः श्रूयते यः च टिड्ढाण इत्यस्य सूत्रस्य कृते अपेक्षितः भवति टित् सः तु टित् नास्ति खलु। सः तु प्रकृते खित् अपि च षित् अस्ति यतः प्रत्ययः खश् विहितः वर्तते। अतः अत्र भवितुं नार्हति। तथापि हरदत्तेन अत्र कथञ्चित् स्तनन्धयी इति प्रयोगः साधितः अस्ति। किम्?
टित्वस्य अवयवे अचरितार्थत्वात् ङीबिति हरदत्तः। नाम इदानीं धेट् एतस्य तर्हि टित्करणं व्यर्थं स्यात्। अतः व्यर्थं स ज्ञापयति यत्र धेट् इति धातुः अस्ति तस्मात् यदि कोऽपि प्रत्ययः कृतः अस्ति तस्मादपि ङी प्रत्ययः भवितुमर्हति, अतः स्तनन्द इति रूपं सिद्धं भवति। अत्र विस्तरेण यद् वक्तव्यं तत् पाग्राद्मादेशः इत्यत्र उक्तं वर्तते। एतत् सूत्रम् अस्माभिः पूर्वं पठितं खलु? एकक्षणं पठितं पठितं। तत्रापि एषः विचारः मया कृतः आसीत् वा? हा, कृतः आसीत् इति चिन्तयामि। धेटष्टित्वात् स्तनन्द इति खशीवङीप प्राप्तः, खशोऽन्यत्र न नेष्यते इति हरदत्तः। अस्तु, हा हा, तर्हि अत्रापि किं रूपं साधितं? हा, स्तनन्धै इति खशीप् नाम खशी इत्यत्र यथा तद्वत् ङी प्राप्तः तद्धयाद् इति रूपं भवति, धै इति न भवति इत्युक्तम्। तर्हि तत्र बालमनोरमायाम् एषः विचारः कृतः अस्ति नागेशेन यत् खण्डितं वर्तते। पश्यन्तु, अत्र किञ्चित् पश्यामः, गत्वा शृण्वन्तु एकवारं, यदि तत्र अवगमनं न भवति चिन्ता मास्तु। हा, तत्र खशी धेटष्टित्वम् आश्रित्य टिढण इति ङेपि यथा धया कन्या इत्यत्र ङी प्राप्तः स ङीपि खशोऽन्यत्र निषिद्धः हरदत्ताः। वस्तुतः अस्तु टिढण इति सूत्रे टिदाद्यवयवाकारस्यैव ग्रहणमिति भाष्यविरोधादिकं चिन्त्यं, न च टित्तुसामर्थ्यादेव स्तनिन्धः इति शब्दान् ङीवाच्यं, दया कन्या इत्यत्रापि ङीप्रसङ्गात्, खशोऽन्यत्र नेष्यते इति प्रमाणाभावात्। एतदस्माभिः विस्तरेण चर्चितमासीत् पूर्वं, सत्यं। तत् प्रामाणिकत्वे गौरादिकत्वं कल्प्यम्। आम्, नाम तत्र विचारः कृतः यदि स्तनन्धः इति रूपं भवद्भिः साधनीयं तर्हि शिद्गौरादिभ्यश्च इत्यनेन कथञ्चित् ङीषं कृत्वा भवद्भिः स्तनन्धः इति प्रयोगः साधनीयः, ङी प्रत्ययः तु न भवति इति पाग्रहाद् महादेशः इति सूत्रस्थं व्याख्यानं विस्तरेण एकवारं पुनः भवन्तः श्रोतुं शक्नुवन्ति। तत्र अस्माभिः एषः विचारः पुनः विस्तरेण कृतः अस्ति, अतः अधुना अत्र बहु न वदामि। अस्तु, अहम् अग्रे गच्छामः। इदानीम् अपरम् उपपदं किमस्ति सूत्रे? नासिका। नासिका उपपदात् तु, नासिका उपपदे सति तु ध्माधातोः अपि खश् भवितुम् अर्हति, धेट धातोः अपि खश् भवितुम् अर्हति इति वार्तिककारेण यथासङ्ख्यस्य नियमस्य अप्रवृत्तिः अत्र ज्ञापिता विशिष्टं वचनं कृत्वा। तद् वयं जानीमः एव। समीचीनम्। इदानीं नासिकन्धमः इति प्रयोगम् आदौ साधयामः। नासिकया धमति इति नासिकन्धमः। ध्मा इति धातुः शब्दाग्निसंयोगयोः भवति, शब्दं कर्तुं भवति, अपि च अग्निसंयोगाः संयोगार्थे अपि भवति। अग्निसंयोगः नाम अग्नेः प्रज्वालने अपि भवति। यथा कश्चन शङ्खवादनं करोति तदा वदामः, ओह, अर्जुनः युद्धात् पूर्वं शङ्खं धमातवान्, अथवा अर्जुनः, यदि वयं तस्मिन्नेव समये स्मः, अर्जुनः शङ्खं धमति, अर्थात् शङ्खगतं शब्दं करोति। गीतायां श्रुतं स्यात् प्रथमाध्याये शङ्खं दध्मौ पृथक् पृथक्, दध्मौ तत्र धमा धातुः अस्ति। माता वेणुधमन्या वेणुधमन्या धमति, अग्निं धमति। पुराकाले चुल्लिकायां काष्ठानि प्रज्वाल्य पाकः क्रियते स्म खलु। तत्र वंशवृक्षस्य वा अथवा लौहस्य वा एका नलिका भवति, लघ्वी भवति, उसकी चौड़ाई लगभग 1 इंच मोटी और 7-8 इंच लंबा। तत्र इति फूत्कारः क्रियते, एवं रीत्या फूत्कारं कृत्वा तदा अग्निः ज्वलति।
तस्मिन् अर्थेऽपि ध्मा धातोः प्रयोगः भवति, धमति इति। अतः हा, तत्र हम्म, प्रकृते नासिकां धमति, यथा शङ्खं धमति तद्वत् नासिकां धमति इति विग्रहे नासिकं धमः इति प्रयोगः साधनीयः अस्ति। समीचीनम्। इदानीं तत्र आदौ अस्य अर्थस्य इतोपि स्पष्टतां कुर्मः। केचन नासिकया अपि शब्दविशेषं कुर्वन्ति, तादृशाः अद्यत्वेपि सन्ति। नाम ये यदि भवन्तः सङ्गीतं किञ्चित् जानन्ति तर्हि कदाचित् तादृशाः जनाः दृष्टाः स्युः। केचन मुखेन बहुविधं शब्दं कुर्वन्ति, पक्षिणां शब्दं कुर्वन्ति, आ, कुक्कुरस्य काकस्य शब्दं कुर्वन्ति, तद्वत् केचन नासिकाद्वारा बहूनां वाद्ययन्त्राणां शब्दमपि कर्तुं समर्थाः भवन्ति। तथा तेषां कश्चन टेलेण्ट् वा गुणः वा भवति। यथा केचन नासिकाय वायलिन् इति उच्यते, प्रायः एकं वाद्ययन्त्रं भवति वायलिन्, तस्य शब्दं कुर्वन्ति। कदाचित् तथा सूक्ष्मतया कुर्वन्ति ते वक्तुमेव न शक्यते, भेदः एव न ज्ञायते यदि वयं साक्षात् न पश्यामः यत् एषः वयलिन् वादयन् अस्ति वा अथवा नासिकया शब्दं कुर्वन् अस्ति वा। अतः तादृशाः नासिकन्धमाः भवन्ति ये नासिकया विविधं शब्दं कुर्वन्ति। तर्हि नासिकां धमति इति विग्रहे नासिका अम् इति कर्मणि उपपते ध्मा धातोः, ध्मा इत्यत्र धकारात् परतः नकारः अकारः नास्ति इति पश्यन्तु, अत्र ध्मा एवं रीत्या अस्ति। एवं ध्मा धातोः खश् प्रत्ययः भवति नासिकास्तनयोर्ध्मा धेटोः इत्यनेन। एकस्य रूपसिद्धिं वदामि, एतस्य रूपसिद्धिः तु ज्ञातपूर्वा एव अस्ति, पश्यन्तु। आम्, ततः का स्थितिः जाता? नासिका ध्मा खश्। सम्यक्। एषः ध्मा धातुः अपि भ्वादिगणीयः एव अस्ति, अतः शप् अपि भवति। नासिका शप् खश्। समासं कुर्वन्तु, सुब्लुक् लुकञ्च कुर्वन्तु। का स्थितिः आगता? नासिका ध्मा खश्, नासिका ध्मा शप् खश्। शपः अपि अ अवशिष्यते, खशः अपि अ अवशिष्यते। सम्यक्। का स्थितिः जाता? नासिका अ अ क्षन्तव्य, नासिका ध्मा अ अ, द्वयोः अकारयोः पररूपम् अतो गुणे इत्यनेन नासिका ध्मा अ। सम्यक्। ततः हा, इदानीं प्रकृते एकं सूत्रम् अस्ति, दीर्घं सूत्रं श्रुतं स्यात्। पाघ्राद्मास्थाम्नादाणदृश्यर्ति सर्तिशतसदां पिबति घृतमतिष्ठमन यच्छ पश्यच्छदहौषीयसीदाः। एवं सप्तमाध्यायस्थं सूत्रं वर्तते। तेन सूत्रेण ध्मा एतस्य स्थाने धम इति आदेशः क्रियते। कः आदेशः? एषः धम इति आदेशः क्रियते। तर्हि का स्थितिः जाता? नासिका धम अ, पुनः तो गुणेत्यनेन पररूपं भवति। नासिका धम। सम्यक्। इदानीं धम एतत् खिदन्तम् अस्ति। आचार्य क्षम्यताम् आचार्य, आम् एकं बृहत् सूत्रम् उक्तवान् खलु, आमां तस्य संख्या वक्तुं शक्नोति? 7378। 78 पाघ्राद्मास्थाम्नादाणदृश्यर्तिसर्तिशतसदां पिबजिघृतमतिष्ठमन यच्छ पश्यत्सदहौषीयसीदाः। अष्टाध्यायी धन्यवादः। जगन्नाथ। अस्तु। हा, ततः इदानीं तत्र का स्थितिः जाता? नासिका धम इति स्थितिः जाता। येन शुनिन्धय इत्यत्र सूत्रं पठितम्।
चित्यनव्ययस्य तेन नासिका इत्यत्र विद्यमानस्य आकारस्य ह्रस्वः भवति। नासिक धम आकारस्य ह्रस्वः अकारः जातः। नासिक धम ततः परम् अरुर्दिशदजन्तस्य मुम् इत्यनेन मुमागमः भवति। नासिक मु धम मकारस्य अनुस्वारः भवति। नासिकन् धम अनुस्वारस्य परसवर्णः इत्यनेन नकारः भवति। नासिकन्धम ततः विभक्तिकार्ये कृते नासिकन्धमः इति रूपं सिद्धं भवति। सम्यक्। इदानीं लोके तादृशाः अपि दृश्यन्ते ये नासिकया पिबन्ति अपि। यथा आयुर्वेदे काश्चन चिकित्साः तादृश्यः वर्तन्ते यत्र औषधविशेषेण नस्यादिकं दीयते। नस्यम् अर्थात् नासिकया अन्तः प्रवेश्यते। एका क्रिया भवति हठयोगे नेति क्रिया। वामनासिकातः जलपानं करणीयं, नाम नासिकायाः वामछिद्रात् जलपानं करणीयं, दक्षिणछिद्रात् निष्कासनीयं। पुनः दक्षिणछिद्रात् जलपानं वा अथवा एवमेव घृतनेतिः अपि भवति, जलनेतिः अपि भवति, क्षीरनेतिः अपि भवति। 50 प्रकारकाणां नेतिक्रियाः भवन्ति आयुर्वेद क्षन्तव्य हठयोग क्षेत्रे। शङ्खप्रक्षालनम् इत्यादयः क्रियाः भवन्ति। तासु एका नेतिक्रिया अपि भवति। धौति वस्ति नेति कपालभाति इत्यादयः क्रियाः भवन्ति। तत्र नेतिः इत्यपि क्रिया भवन्ति। तत्र यः क्रियां करोति तेन नासिकन्धयेन भाव्यं भवति। अपि च अद्यत्वेपि नासिकन्धयाः बहवः भवन्ति। अहं क्वचित् चलनचित्रे दृष्टवान्। चलनचित्रादपि पूर्वम् अहं तत्र बाल्यं स्मरामि। मम मम पिता एकत्र यत्र उद्योगं करोति स्म तत्र पार्श्वे एव पर्वतक्षेत्रे उष्ट्राः स्थापिताः आसन् केनचन। सः उष्ट्रेषु वंशवृक्षाणां स्थापनं कृत्वा अरण्यात् नगरं प्रति नयति स्म। अहं पश्यामि स्म स उष्ट्रस्य तेषु उष्ट्रेषु एकः उष्ट्रः व्यसनासक्तः आसीत्। स धूम्रपानं करोति स्म, धूमपानं करोति स्म। तर्हि तस्य यः स्वामी आसीत् सः तस्य एकं किमपि धूमदण्डिकाम् अर्थात् सिगरेट् वा बीडी वा किमपि तत्र किमपि मेलयति स्म। किं न वा न ज्ञायते, तम्बाकु वा अन्यविधं वा न ज्ञायते। मेलयित्वा प्रज्वालयति स्म। तदा उष्ट्रस्य नासिकायां स्थापयति स्म। उष्ट्रः दीर्घं श्वासं स्वीकृत्य एकस्मिन् पर्याये एव समग्रम् अपि सिगरेट् नासिकया धयति स्म, नाम धूमपानं करोति स्म। अतः सः उष्ट्रः अपि नासिकन्धयः भवितुमर्हति। एवं खलु। अतः अपि च चलनचित्रेषु पश्यामि अहं कदाचित् किमपि चित्रं पश्यामि चेत् तत्र किमपि युवानः वा अथवा कश्चन जनः किमपि एडिक्शन् कुर्वन् भवति किमपि, तर्हि बहुविधानि व्यसनानि तेषां तादृशानि सन्ति यानि नासिकया तैः पीयन्ते, मुखेन न पीयन्ते। तत् किमर्थं तत्तु ते एव जानीयुः। कदाचित् अधिकः प्रभावः नासिकया पाने सति स्यात् वा इति। अतः तेऽपि नासिकान्धयः भवितुम् अर्हन्ति। अतः विभिन्नसन्दर्भे नासिकन्धयः इति प्रयोगः अस्माभिः कर्तुं शक्यते। तर्हि नासिकां धयति। वस्तुतः नासिकां धयति इत्यत्र तु सः अर्थः न लभ्यते यः मया उक्तः। मया उक्तः यः अर्थः तर्हि तु सः एवं स्यात्, नासिकया धयति इति। यतः पानक्रियायां तर्हि नासिकाकर्णं भविष्यति। ओहोहो, अधुना अवगतवान्। लाक्षणिकः प्रयोगः अस्ति। ते अर्थाः न सन्ति अत्र ये मया उक्ताः। सा तु मम ऊहा एव
अस्ति, परन्तु तथा भवति लोके, तत् सत्यं। तथा प्रयोगश्चेत् प्रकारान्तरेण सिद्धिः द्रष्टव्या, कदाचित् नासिकन्धय इति तत्र नापि स्यात्। अत्र अत्र कश्चन दुष्टः अर्थः अस्ति, तद् वदामि। कः अर्थः अस्ति? यदा कस्यचित् प्रतिश्यायः जायते, प्रतिश्यायः नाम अ, पीनसः, पीनसः नाम कफरोगः, हिंदी में बोलते हैं जुखाम। मतलब कि नासिका से जो है लगातार लगातार कुछ ना कुछ मटेरियल, गंगा जमुना निकलती ही रहती है। अस्तु, तदा लघु लघु बालाः भवन्ति अथवा केचन भवन्ति, ते पार्श्वे एतत् न स्थापयन्ति, किं करवस्त्रं न स्थापयन्ति। अतः पुनः पुनः एवं कुर्वन्तः भवन्ति, नाम जो मटेरियल बाहर जिसको निकालना है उसको अंदर ही खींचते रहते हैं। अतः लक्षणया एषः प्रयोगः अत्र साधनीयः। अन्यथा नासिकायाः पानं कथं सम्भवति? न वा? अधिकाधिकं कश्चन मांसाहारी कस्यचित् नासिकां खादेत्, पानं तु न कुर्यात्, एवं खलु? अतः एतादृशसन्दर्भे व्याख्यातृभिः यद्यपि एवं रीत्या विस्तरेण अर्थचिन्तनं न कृतम् अस्ति, भवन्तः एकवारं पश्यामः अत्र नासिकन्ध किमपि नास्ति, पश्यन्तु, एतावदुक्तं स्वाहा। परन्तु कस्मिन् सन्दर्भे प्रयोगः भवितुमर्हति इति किञ्चित् अत्र मया विचारः कृतः। कोशे पश्यामः एकवारं स्यात् वा इति, शब्दकल्पद्रुमं पश्यामि, किमपि अर्थ नाम क्वचित् व्यवहारः कृतः अस्ति यदि, हा अस्ति अस्ति, नासिकन्धयः इति अस्ति शब्दकल्पद्रुमे, तत् पश्यामि। नासिकां नासास्थजलन्धया, तदेव तदेव यथा मया उक्तं, शब्दकल्पद्रुमे पश्यन्तु, नासिकां नासास्थल स्थजलं धयति, लक्षणेन, नाम नासिकायां यत् जलं वर्तते तद् धयति इति। नासिकायाः पानं न शक्यते, परन्तु तत्र विद्यमानं जलं रोगकारणात् वा प्रकारान्तरेण वा यत् तत्र वर्तमानं वर्तते, तत् नासिकयैव तस्य पानं करोति यः, सः नासिकन्धयः। एवं रीत्या अत्र विचारः करणीयः। नाडीमुष्टयोश्च इत्यतः वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनकक्षायाम् एतावत् पर्याप्तम्। अद्यतनपाठे यदि कोऽपि प्रश्नः तर्हि कृपया पृच्छतां मान्यः। अस्तु, तर्हि अद्यतनविचारितः विषयः अवगतो वा? हरिः ओम्। केऽपि सन्ति अत्र उपलब्धाः? अवगतः वा? आम् आम् महोदय। महोदय, समीचीनं। स्पष्टतया अवगतम्। तर्हि ह्रस्वस्य सूत्र किम् अस्ति? ह्रस्व कर्तुं नासिकम्। तत्र खित्यनव्ययस्य इति अस्तु, आम्। गतकक्षायां पठितं तत् सूत्रम्। अहम् अस्तु इरेग्युलर् अस्मि। अस्तु अस्तु, पश्यन्तु, तत्र ध्वनिमुद्रणानि अस्तु, स्थापितानि सन्ति, हा, तत्र श्रोतुं हा, शक्नुवन्ति। तर्हि द्रक्ष्यामि। मङ्गलाचरणं कुर्मः। अस्तु। आम् महोदय। ॐ विश्वानि देव सवितर्दुरितानि परासुव, यद्भद्रं तन्न आसुव, श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिः हरदिवन्तोष्ठूयमानोऽप्यगुणो विभुर्विजयते तराम्। पूर्वार्थे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अधः कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणस्यास्य 38 एष पाठः अस्माकं क्रमे सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं विषयमादाय उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः।